गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हेत्वाभास सामान्य लक्षणं द्रष्टव्यम् अस्ति। हेत्वाभास सामान्य लक्षणं तु सरलया रीत्या ज्ञातुं शक्यते, किन्तु यदा प्रत्येकं दोषस्य लक्षणं वक्तव्यं तदा व्याप्यत्वं नाम किं, व्यापकत्वं नाम किं, व्याप्तिः का, एतत् सर्वं ज्ञातव्यं भविष्यति। यद्यपि भवन्तः इदं जानीयुः व्याप्यं नाम किं, व्यापकं नाम किं, तथापि संक्षेपेण तदुक्त्वा पश्चात् हेत्वाभास सामान्य लक्षणं निरूप्यते। यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिः वर्तते। धूमः व्याप्यः वर्तते, वह्निस्तु व्यापको वर्तते। धूमे व्याप्यत्वं वर्तते, वह्नौ व्यापकत्वं वर्तते। किमर्थं धूमः व्याप्यः इति उच्यते? व्याप्यं नाम किं, व्यापकं नाम किम् इति भवन्तः जानन्ति वा? व्याप्यं नाम किं, व्यापकं नाम किं? न्यूनदेशवृत्तित्वं व्याप्यत्वम्, अधिकदेशवृत्तित्वं व्यापकत्वम् इति सर्वे जानन्ति खलु? यदि अहं वदामि इदं सम्यक् नास्ति तर्हि दुःखं भवेद्वा? न्यूनदेशवृत्तित्वम् अधिकदेशवृत्तित्वम् इति श्रुतं खलु? तर्हि धूमः व्याप्यः कुतः? वह्न्यपेक्षया न्यूने देशे वर्तते इति कृत्वा। इदम् उपपादयितुं शक्यते वा भवद्भिः? वह्निः यावत्सु देशेषु वर्तते तदपेक्षया न्यूने देशे धूमो वर्तते इति वक्तुं शक्यते वा? कथम्? अयोगोलके वह्निरस्ति, धूमः नास्ति। सम्यक्। अतः वह्नेः
अधिकदेशवृत्तित्वं धूमस्य न्यूनदेशवृत्तित्वम्। एवं खलु? सम्यक्। अहम् अन्यदेकं स्थलं वदामि, तत्रापि एवं रूपेण वक्तुं शक्नुवन्ति वा इति पश्यन्तु। इदं वाच्यं ज्ञेयत्वात् इति एकः अनुमानप्रयोगः। इदं वाच्यं ज्ञेयत्वात्। सम्यक्। अत्र किं स्यात् व्याप्यं किञ्च व्यापकम् इति वक्तुं शक्यते वा? न शक्यते वा? तर्हि एकं सरलं नियमं वदामि। अनुमानप्रयोगः यदि समीचीनः तर्हि तत्र यो हेतुः सः सर्वदापि व्याप्यः, यत् साध्यं तत् सर्वदापि व्यापकम्। अनुमानप्रयोगः समीचीनः चेत्, अनुमानप्रयोगः एव दुष्टः चेत् किमपि कर्तुं न शक्यते। पर्वतो धूमवान् वह्निमत्वात्, अयं दुष्टः प्रयोगः। तर्हि एतादृशस्थले हेतुर्धूमः, साध्यं धूमः, हेतुः वह्निः, त्रिवह्नौ व्याप्यत्वं वर्तते, साध्ये धूमे व्यापकत्वं वर्तते इति न वक्तुं शक्यते। सम्यक्। किन्तु इदं स्मरन्तु, अनुमानप्रयोगः यदि समीचीनो वर्तते, अनुमानप्रयोगः समीचीनो वर्तते इत्यस्य कः आशयः? हेतुः यदि दुष्टो नास्ति तर्हि सद्धेतुर्वर्तते हेत्वाभासो नास्ति इत्याशयः। अनुमानप्रयोगः समीचीनः कदा भवति? हेतुः दुष्टो नास्ति चेत्। यस्मिन् अनुमानप्रयोगे सद्धेतुर्वर्तते सः अनुमानप्रयोगः समीचीनः इति उच्यते। सम्यक्। तर्हि समीचीनः अनुमानप्रयोगः अस्ति चेत् तत्र यो हेतुः सः सर्वदापि व्याप्यः, तत्र यत् साध्यं तत् सर्वदापि व्यापकम्। अत्र विप्रतिपत्तिर्नास्त्येव। अनुमानप्रयोगः यदि अत्यन्तं समीचीनः तर्हि साध्यं सर्वदापि व्यापकं भवति, हेतुः सर्वदापि व्याप्यो भवति। सम्यक्। पर्वतो वह्निमान् धूमात् इति समीचीनः अनुमानप्रयोगः धूमवत्वेन हेतुना वह्निः साधयितुं शक्यते। धूमः तत्र हेतुः व्याप्यः, वह्निस्तत्र साध्यः व्यापकः। सम्यक्। तत्र भवन्तः किम् उक्तवन्तः इत्युक्ते धूमे न्यूनदेशवृत्तित्वं वर्तते, अतः धूमः व्याप्यः। वह्नौ अधिकदेशवृत्तित्वं वर्तते, अतः वह्निः व्यापकः इति खलु उच्यते। तर्हि अहम् अन्यम् एकं समीचीनम् अनुमानप्रयोगं करोमि, तत्र किं व्याप्यं किं व्यापकम् इति उच्यताम्। इदं वाच्यं ज्ञेयत्वात्। समीचीनः अनुमानप्रयोगः, अत्र कोऽपि दोषो नास्ति, हेत्वाभासो नास्ति। सम्यक्। इदं वाच्यं ज्ञेयत्वात्। अत्र हेतुः कः? ज्ञेयत्वं हेतुः। साध्यं किम्? पर्वतो वह्निमान् इत्यत्र साध्यं किम्? वह्निमान् साध्यं न, वह्निमान् पर्वतः खलु। साध्यं किम्? वह्निमत्वं। तर्हि इदं वाच्यम् इति मया उच्यते, तर्हि साध्यं किम्? वाच्यत्वं। तर्हि वाच्यमिति किम्? साध्यनिर्देशः। पक्षः साध्यवत्तया निर्दिश्यते। इदं वाच्यं ज्ञेयत्वात्। वाच्यत्वं साध्यं, ज्ञेयत्वं हेतुः। सम्यक्। पूर्वोक्तः नियमः स्मर्तव्यः। यदि अनुमानप्रयोगः समीचीनः तर्हि हेतुः व्याप्यो भवति, साध्यं व्यापकं भवति। सम्यक्। अत्र कः हेतुः? ज्ञेयत्वं। साध्यं किं? वाच्यत्वं। तर्हि वाच्यत्वं व्यापकं, ज्ञेयत्वं व्याप्यं। सम्यक्। इदानीं कस्य अधिकदेशवृत्तित्वं वर्तते, कस्य न्यूनदेशवृत्तित्वं वर्तते? वदन्तु।
वाच्यत्वस्य वाच्यत्वं साध्यं ज्ञेयत्वं हेतुः कस्य अधिकदेशवृत्तित्वं कस्य न्यूनदेशवृत्तित्वं वाच्यत्वम् इति पदार्थो ज्ञायते वा किं नाम वाच्यत्वं कः घटः कलशः इति वदुत्तरमस्ति इदं वाच्यत्वं नाम किम् अभिधेयत्वम् अस्तु अभिधेयत्वं नाम किम् वाच्यत्वम् अभिधेयत्वं नाम किम् शब्दबोध्यत्वं शक्त्या वृत्त्या शब्देन यत् बोधयितुं शक्यते तद् वाच्यम् इति उच्यते सम्यक् सम्यक् खलु अन्यथा न चिन्तयति खलु किञ्चित् मध्ये जोक् कर्तुं शक्यते अवगतं तर्हि इदानीम् उच्यतां ज्ञेयत्वम् अधिकदेशवृत्ति वा वाच्यत्वम् अधिकदेशवृत्ति वा समदेशवृत्ति वा इत्युक्ते द्वयोः समानः अर्थो न ज्ञेयत्वं नाम किम् ज्ञेयत्वं नाम किम् ज्ञानविषयत्वम् इति यत् ज्ञातुं शक्यते तत् ज्ञेयम् इति उच्यते यत् ज्ञानस्य विषयो भवति तत् ज्ञेयम् इति उच्यते तर्हि ज्ञेयत्वं नाम ज्ञानविषयत्वं वाच्यत्वं नाम ज्ञानविषयत्वं न शक्त्या वृत्त्या शब्दबोध्यत्वम् अन्यः पदार्थः वाच्यत्वम् अन्यत् ज्ञेयत्वम् अन्यत् अन्यथा पर्वतो वह्निमान् वह्नेः इति वत् स्यात् अवगतं वा साध्यहेत्वोः ऐक्यं यदि स्यात् तर्हि कः दोषः साध्यहेत्वोः ऐक्यं यदि स्यात् तर्हि कः दोषः यः हेतुः तदेव साध्यं चेत् कः दोषः सिद्धसाधनं भविष्यति भोः यतो हि पक्षधर्मता ज्ञाने पक्षे हेतुरस्ति इति अवगतं पर्वतो धूमवान् इति अवगतं सत्यं खलु पक्षधर्मता ज्ञानम् आदौ अपेक्षितं न वा तर्हि पक्षे हेतुरस्ति इति अवगतं हेतुः साध्यम् इत्यनयोरैक्यमपि अस्ति तर्हि पक्षे साध्यमस्ति इत्यपि अवगतं सिद्धसाधनं भवति साध्यहेत्वोः ऐक्ये सिद्धसाधनं भवति सिद्धिः अनुमितिं प्रतिबध्नाति सम्यक् वा अवगम्यते अतः ज्ञेयत्वमन्यत् वाच्यत्वमन्यत् तयोरैक्यं नास्ति पदार्थो भिद्यते सम्यक् किम् अधिकदेशवृत्ति किं न्यूनदेशवृत्ति इति उच्यताम् वाच्यत्वम् अधिकदेशवृत्ति ज्ञेयत्वं न्यूनदेशवृत्ति इत्युक्ते यथा भवद्भिः अयोगोलकम् उदाहृतं तद्वदेकम् उदाहरणम् उच्यताम् यत्र वाच्यत्वमस्ति ज्ञेयत्वं तु नास्ति अस्तु इदं स्थलं क्लिष्टमस्ति खलु अहं सरलं स्थलं वदामि सा गौः सास्नादिमत्वात् समीचीनः अनुमानप्रयोगः यत्र यत्र सास्नादिमत्वं तत्र तत्र गोत्वं सम्यक् तर्हि तां व्यक्तिं पक्षीकृत्य मया किं साध्यते गोत्वं साध्यते केन हेतुना सास्नादिमत्वेन हेतुना सा गौः सास्नादिमत्वात् सम्यक् तर्हि अत्र व्याप्यं किं व्यापकं किम् यदि अनुमानप्रयोगः समीचीनः तर्हि हेतुः व्याप्यो भवति साध्यं व्यापकं भवति अत्र कः हेतुः किं साध्यं सास्नादिमत्वं हेतुः गोत्वं साध्यं तर्हि सास्नादिमत्वं व्याप्यं गोत्वं व्यापकं न भवति वा तर्हि
व्याप्यत्वं नाम व्याप्यत्वं व्यापकत्वं च पूर्वोक्तरीत्या अधिकदेशवृत्तित्वं वा न्यूनदेशवृत्तित्वं वा इति न वक्तुं शक्यते इति अङ्गीक्रियताम्। केवलं धूमवह्नोः स्थले न्यूनदेशवृत्तित्वं धूमस्य अधिकदेशवृत्तित्वं वह्नेः इति उपपादयितुं शक्यते, किन्तु बहुत्र स्थलेषु न शक्यते तत्। इदानीं व्याप्यस्य लक्षणं किम् इति यदा मया वक्तव्यं तदानीं सर्वेषु व्याप्येषु अनुगतं किञ्चित् लक्षणं वक्तव्यं न वा? केवलं धूमे न्यूनदेशवृत्तित्वम् आगच्छति, अतः धूमस्य व्याप्यत्वं, किन्तु सास्नादिमत्वे न आगच्छति खलु। सास्नादिमत्वं यत्र यत्र वर्तते तत्र तत्र गोत्वं वर्तते एव, यत्र यत्र गोत्वं वर्तते तत्र तत्र सास्नादिमत्वं वर्तते एव। सम्यक्। तर्हि कथं न्यूनदेशवृत्तित्वं व्याप्यत्वम् अधिकदेशवृत्तित्वं व्यापकत्वम् इति उच्यते? मम विवक्षा अवगता वा? किन्तु बालपाठे एवमेव निरूपयन्ति। तर्कसङ्ग्रहपाठनावसरे व्याप्यत्वं नाम किं व्याप्यत्वं नाम किम् इत्युक्ते इदमेव निरूपणं मयापि श्रुतमस्ति। अधिकदेशवृत्तित्वं व्यापकत्वं न्यूनदेशवृत्तित्वं व्याप्यत्वम् इति मयापि श्रुतमस्ति। किन्तु सा न वस्तुस्थितिः। तद्व्याप्यत्वं व्यापकत्वं च अन्यादृशम्। अधिकदेशवृत्तित्वं व्यापकत्वं न्यूनदेशवृत्तित्वं व्याप्यत्वम् इति कुत्र? अनुमानप्रयोगस्थले न। अनुमानप्रयोगस्थले एतादृशं व्याप्यत्वं वा व्यापकत्वं वा न विवक्षितमस्ति। किन्तु सामान्यम् इति कश्चित् पदार्थो वर्तते खलु, नित्यम् एकम् अनेकानुगतं सामान्यं जातिः इति अस्माभिः व्यवह्रियते। तत्र पराजातिः वर्तते, अपराजातिः वर्तते इति श्रुतं खलु। सत्ताजातिः, पराजातिः। तदपेक्षया द्रव्यत्वं, पृथिवीत्वं, घटत्वम् एतत् सर्वम् अपराजातिः इति उच्यते खलु। तत्र परत्वं नाम अधिकदेशवृत्तित्वम्, अपरत्वं नाम व्यापिका जातिः सत्ता। पृथिवीत्वं तु व्याप्या जातिः, द्रव्यत्वं व्याप्या जातिः। तत्र व्याप्यत्वं व्यापकत्वम् अधिकदेशवृत्तित्वं वा न्यूनदेशवृत्तित्वं वा। अयं धर्मः व्यापको वा व्याप्यो वा, इयं जातिः। पश्यन्तु, पृथिवीत्वजातिः, द्रव्यत्वापेक्षया व्याप्या जातिः, घटत्वापेक्षया व्यापिका जातिः। सम्यक्। तत्र व्याप्यत्वं नाम किं? न्यूनदेशवृत्तित्वं। व्यापकत्वं नाम किम्? अधिकदेशवृत्तित्वं। तादृशस्थले अनुमानप्रयोगस्थले न। सम्यक् वा? मम विवक्षा अवगम्यते वा? एवं व्यवहारो दृश्यते। द्रव्यत्वं सत्तापेक्षया व्याप्या जातिः, पृथिवीत्वापेक्षया व्यापिका जातिः। सम्यक्। यतोहि सत्तायाः अधिकदेशवृत्तित्वं वर्तते। सत्ता तु द्रव्येषु गुणेषु कर्मसु च भवति। सत्तायाः अधिकदेशवृत्तित्वं वर्तते। द्रव्यत्वं कुत्र भवति? द्रव्येषु एव भवति। अतः सत्तापेक्षया द्रव्यत्वं व्याप्या जातिः, सत्तापेक्षया द्रव्यत्वं व्याप्यं न्यूनदेशवृत्तित्वात् इति उच्यते। तादृशस्थले व्याप्यत्वं नाम न्यूनदेशवृत्तित्वं, व्यापकत्वं नाम अधिकदेशवृत्तित्वम्। अनुमानप्रयोगस्थले न सः नियमः। अवगतं वा? स्पष्टमस्ति। द्रव्यत्वं सत्तापेक्षया व्याप्यं, पृथिवीत्वापेक्षया व्यापकं। पृथिवीत्वं तु पृथिव्यामेव वर्तते, द्रव्यत्वं तु नवसु द्रव्येषु वर्तते। तर्हि द्रव्यत्वस्य पृथिवीत्वापेक्षया अधिकदेशवृत्तित्वं वर्तते, सत्तापेक्षया न्यूनदेशवृत्तित्वं वर्तते। अतः द्रव्यत्वं पृथिवीत्वापेक्षया व्यापकं, सत्तायाः अपेक्षया व्याप्यं। तादृशस्थले अधिकदेशवृत्तित्वं, न्यूनदेशवृत्तित्वम् इत्यादि व्यवहारः संगच्छते। अनुमानप्रयोगे न संगच्छते। यद्यपि वह्निधूमयोः स्थले कथञ्चित् भवन्तः निरूपयन्ति वह्नेः अधिकदेशवृत्तित्वम् अस्ति, धूमस्य न्यूनदेशवृत्तित्वम् अस्ति, किन्तु अधुनैव मया अनुमानमुक्तं खलु, इदं वाच्यं नेयत्वात्। अत्र
यत्र यत्र वाच्यत्वं तत्र तत्र ज्ञेयत्वं, यत्र यत्र ज्ञेयत्वं तत्र तत्र वाच्यत्वं। कथं न्यूनदेशवृत्तित्वं कस्य निर्धारणीयं? समानदेशवृत्तित्वमेव वर्तते। वाच्यत्वज्ञेयत्वयोः समानदेशवृत्तित्वं वर्तते। तर्हि किं व्याप्यं किं व्यापकमिति कथं निर्णेयम् इत्युक्ते अन्यल्लक्षणं न्यूनदेशवृत्तित्वं वा अधिकदेशवृत्तित्वं वा व्याप्यस्य वा व्यापकस्य वा लक्षणं न। सम्यक् अन्यत् किञ्चित् लक्षणं निरूपणीयम् अस्ति। यदस्माभिः न्यूनदेशवृत्तित्वम् अधिकदेशवृत्तित्वम् इति पठितं तत् का जातिः किमपेक्षया व्याप्या किमपेक्षया व्यापिका तत्र योजनीयम्। दुष्टमिति मया न उच्यते। व्याप्यत्वं तत्र पारिभाषिकम्। इयं जातिः व्याप्या वा व्यापिका वा इति कथं निर्णेतव्यम् इत्युक्ते न्यूनदेशवृत्तित्वम् अस्ति वा अधिकदेशवृत्तित्वम् अस्ति वा इति दृष्ट्वा निर्णेतव्यम्। किन्तु सा टर्मिनोलॉजी तद् टर्म् अत्र अनुमानप्रयोगेन अपेक्षितमिति अवगम्यते वा? श्वः गत्वा एवं न वदन्तु न्यूनदेशवृत्तित्वं व्याप्यत्वम् इति निराकृतम् आचार्येण। तत् तत्र अन्यत्र अस्ति एव। तत् अनुमानप्रयोगस्थले तन्न अपेक्षितमिति। सम्यक् अनुमानप्रयोगस्थले व्याप्यत्वम् अन्यत् व्यापकत्वम् अन्यत्। जानन्ति वा? तदभाववदवृत्तित्वं व्याप्यत्वं, तदभाववदवृत्तित्वं तदभाववदवृत्तित्वम् अस्तु लिखितं वा? तदभाववदवृत्तित्वं व्याप्यत्वं। सम्यक्। तर्हि समन्वयः कर्तव्यः। धूमे सर्वत्रापि हेतौ भवेत्। तदभाववदवृत्तित्वं कुत्र भवेत् इत्युक्ते हेतौ समन्वयः कर्तव्यः। व्याप्यः सर्वदापि हेतुः। सर्वदापि इत्युक्ते व्याप्तिः यदि समीचीना तर्हि हेत्वाभासो नास्ति सद्धेतुस्थलं वर्तते चेत् व्याप्यत्वं हेतौ अन्वेति इति वक्तव्यम्। व्याप्यत्वं सर्वदा कुत्र? हेतौ। तर्हि इदानीं समन्वयः कुत्र? व्याप्यत्वं कुत्र अस्ति इति मया वक्तव्यं। धूमे अस्ति इति वक्तव्यं। सम्यक्। तदभाववदवृत्तित्वं धूमे अस्ति इति निरूपणीयमस्ति। यदा व्याप्यत्वं धूमे समन्वेति इति मया वक्तव्यं तदानीं तत्पदेन व्यापकं स्वीकर्तव्यम्। व्यापकम् आरभ्य व्याप्य समन्वयः कर्तव्यः अस्ति। तदभाववदवृत्तित्वम् इत्यत्र तत्पदेन व्यापकं स्वीकर्तव्यम्। सम्यक् वा? तत् व्यापकं, तदभावः व्यापका भावः, तदभाववान् कश्चिद् वर्तते इति क्रमेण समन्वयः कर्तव्यः। इदानीं धूमे व्याप्यत्वम् अस्ति इति मया वक्तव्यं चेत् आरम्भः क्व कर्तव्यः? तत् वह्निः। सम्यक्। तत्पदेन व्यापकं गृह्यते। प्रकृते वह्निः व्यापकः, तर्हि तत् वह्निः। स्पष्टं? तदभावः वह्न्यभावः। सम्यक्। तदभावः कुत्र अस्ति? महाह्रदे अस्ति। इदं जानन्ति वा? तदभाववदवृत्तित्वं जानन्ति वा? तर्हि किमर्थं न उक्तं जानीमः इति? न्यूनदेशवृत्तित्वम् इति किमर्थम् उच्यते? जानन्ति वा इदं? तर्हि अहं कस्य समन्वयं कुर्मः एव? ज्ञातं खलु? व्याप्तिलक्षणं वा? साध्यवदवृत्तित्वं। किं निश्चयं करोतु। साध्यवदवृत्तित्वं वा साध्याभाववदवृत्तित्वं वा? तु व्याप्तिः तिष्ठतु। व्याप्तिविषये चर्चाम् अनन्तरं कुर्मः। इदानीं तु व्याप्यं नाम किम् इति खलु चर्चा। इदं जानन्ति? तदभाववदवृत्तित्वं तत् वह्निः, तदभावः वह्न्यभावः, तदभाववान् महाह्रदः। तद्वृत्तिः मीनशैवलादौ। अवृत्तिः अवृत्तिः धूमः, अवृत्तित्वं धूमे, व्याप्यत्वं धूमे। सम्यक् जातमेव। तर्हि इदं जानन्ति भवन्तः। एवं। तर्हि शृण्वन्तु। मन्दं इदमेव मन्दं मन्दं वदामि।
तत् वह्निः तदभावः वह्न्यभावः तदभाववान् इत्युक्ते वह्निः कुत्र नास्ति वह्न्यभावः कुत्र वर्तते महाह्रदे महाह्रदः ज्ञायते हाँ सरित् समुद्रादिः अन्यः अर्थः ज्ञायते वा महाह्रदपदस्य विष्णुः इत्यर्थः विष्णुसहस्रनाम्नि वर्तते महाह्रदः इति अस्ति विष्णुः इत्यर्थः सम्यक् तत् वह्निः तदभावः वह्न्यभावः तदभाववान् वन्यभाववान् महाह्रदः तत्र किं वर्तते मीनशैवलादिकं वर्तते किं न वर्तते धूमः न वर्तते तर्हि तदभाववद्वृत्तिः मीनशैवलादिः तदभाववदवृत्तिः धूमः तदभाववदवृत्तित्वं धूमे सम्यक् अवगम्यते तर्हि धूमे व्याप्यत्वं वर्तते इत्यस्य कोऽर्थः तदभाववदवृत्तित्वं वर्तते इत्यर्थः कः न अर्थः न्यूनदेशवृत्तित्वं वर्तते इति न अर्थः धूमे न्यूनदेशवृत्तित्वं वर्तताम् किन्तु यतः न्यूनदेशवृत्तित्वं वर्तते अतः व्याप्यः इति सम्यक् नास्ति यतोहि अन्यत्र स्थले इदं लक्षणं न योजयितुं शक्यते सम्यक् वा तदभाववदवृत्तित्वं तत्पदेन व्यापकं गृह्यते तत् वह्निः तदभावः वह्न्यभावः तदभाववान् महाह्रदः तदभाववद्वृत्तिः मीनादिकं तदभाववदवृत्तिः धूमः तदभाववदवृत्तित्वं धूमे व्याप्यत्वं धूमे एवं समन्वयः कर्तव्यः सम्यक् तर्हि व्यापकं नाम किमित्यपि जानन्ति भवन्तः तदेव भवन्तः जानन्ति खलु तदभाववदवृत्तित्वं व्याप्यत्वं ज्ञायते चेत् व्यापकत्वं नाम किमित्यपि जानीयुः भोः किं नाम व्यापकम् न जानन्ति वा व्याप्यं तु पठितं व्यापकं तावन्न पठितम् पठितं स्यात् स्मरणे नास्ति लिखन्तु तर्हि स्मरणं नाम संस्कारस्य उद्बोधो भवति वा इति पश्यामः तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं व्यापकत्वं तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं व्यापकत्वं इदम् अत्यन्तं बेसिक् मुक्तावल्यां महान् परिष्कारः अस्ति तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं लिखितं वा स्मर्यते वा पश्यन्तु व्यापकत्वं खलु इदं तर्हि तत्पदेन व्याप्यं ग्राह्यं सम्यक् तत् धूमः तदधिकरणं पर्वतः मास्तु महानसः भवतु पर्वतः इदानीं सन्दिग्धसाध्यवान् खलु वर्तते निश्चितं धूमः यत्र निश्चितः तदेकं स्थलं स्वीकुर्मः महानसः तत् धूमः तदधिकरणं महानसः तदधिकरणवृत्तिः यः अत्यन्ताभावः तस्मिन् अधिकरणे कः अत्यन्ताभावः वर्तते घटपटादीनां महानसे घटो नास्ति वा
महानसे घटो नास्ति वा? तर्हि महानसे जलं नास्ति वा? इत्युक्ते इदम् एवं प्रष्टुं शक्यते, घटो नास्ति वा जलं नास्ति वा, किन्तु नैयायिकानां शास्त्रमर्यादा वर्तते। उदासीनस्य कस्यचित् अभावः वक्तव्यः चेत् घटाभावः एव सः। अस्तु वा? मैक्सिमम पटाभावः, किन्तु कदाचित् तदपि महानसे पटो नास्ति वा इत्यपि वदेयुः। पटः अपि अस्ति, घटोपि अस्ति, जलमपि अस्ति। अतः शास्त्रमर्यादामनुसृत्य घटो नास्ति इति स्वीकृत्य अग्रे गच्छामः। सम्यक्? तत् धूमः, तदधिकरणं महानसः, धूमाधिकरणं महानसः, तद्वृत्तिः यः अत्यन्ताभावः इत्युक्ते वह्नेरत्यन्ताभावः वक्तुं न शक्यते वह्नेस्तत्र सत्त्वात्। सम्यक्? तर्हि कः अत्यन्ताभावः? उदासीनस्य कस्यचित् अत्यन्ताभावो वक्तव्यः। अहं सद्यः घटाभावः इति वदामि। सम्यक्? तत् धूमः, तदधिकरणं महानसः, तदधिकरणवृत्तिः यः अत्यन्ताभावः इत्युक्ते न हि वह्नेरत्यन्ताभावः वक्तुं शक्यते वह्नेस्तत्र सत्त्वात्। किं तर्हि? घटात्यन्ताभावः। तदधिकरणवृत्तिः यः अत्यन्ताभावः, घटात्यन्ताभावः, तस्य प्रतियोगी घटः। प्रतियोगित्वं घटे, अप्रतियोगी वह्निः, अप्रतियोगित्वं वह्नौ। सम्यक्? तत् कश्चित् दोषः कृतः मया, अवगतं वा? भाषायां दोषः कृतः, अवगतं वा? पश्यन्तु, केवलं प्रतियोगी वह्निः इति न, तादृशप्रतियोगी पूर्णं लक्षणमस्ति। तत् पुनः पुनः नैयायिकैर्न उच्यते इति कृत्वा प्रतियोगी घटः, प्रतियोगित्वं घटे, अप्रतियोगी वह्निः, केवलम् अप्रतियोगी इति न, तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगी इति आशयः। सम्यक्? तत् आलस्यमस्ति, समयो नास्ति इति कृत्वा तथा उच्यते, किन्तु तत् सर्वं पूर्णम् अपेक्षितं। स्पष्टं वक्तव्यं चेत् पूर्णमेव वक्तव्यं। सम्यक्? तत् धूमः, तदधिकरणं महानसः, तद्वृत्तिः इति न, तदधिकरणवृत्तिः यः अत्यन्ताभावः इत्युक्ते न हि वह्नेरत्यन्ताभावः वक्तुं शक्यते वह्नेस्तत्र सत्त्वात्। किं तर्हि? घटात्यन्ताभावः। तादृश अत्यन्ताभावस्य प्रतियोगी घटः, तादृश अत्यन्ताभावस्य अप्रतियोगी वह्निः, तादृश अत्यन्ताभावप्रतियोगित्वं घटे, तादृश अत्यन्ताभाव अप्रतियोगित्वं वह्नौ, तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वं वह्नौ, व्यापकत्वं वह्नौ। सम्यक् वा? एवमेव वक्तव्यम्। अवगतम्? स्पष्टम्? तर्हि इयं गौः सास्नादिमत्वादित्यत्र कुर्मः एकवारम्। इयं गौः सास्नादिमत्वादिति सद्धेतु स्थलं वर्तते। अत्र सास्नादिमत्वं हेतुः, गोत्वं साध्यं। हेतुः सर्वदा व्याप्यो भवति, साध्यं सर्वदा व्यापकं भवति। तर्हि हेतौ व्याप्यत्वम् आगच्छेत्, साध्ये व्यापकत्वम् आगच्छेत्। सम्यक् कर्तुं शक्यते? आदौ तदभाववदवृत्तित्वं सास्नादिमत्वे आनेतव्यं, तदानीमेव सास्नादिमत्वं व्याप्यम् इति व्यवहर्तुं शक्येत। लेखनीयं वा इदं? किञ्चित् इमेजिन् कर्तुं शक्यते खलु? एकम् अर्धं पिरामिड् भविष्यति, तत् तदभावः, तदभाववान् इति क्रमेण। सम्यक्? तदभाववदवृत्तित्वं व्याप्यत्वं हेतौ सास्नादिमत्वे अपेक्षितं। तर्हि तत्पदेन किं स्वीक्रियताम्? गोत्वं, गौः न, इदं वाच्यं, इदं सा गौः सास्नादिमत्वादित्यत्र गोत्वं साध्यं, सास्नादिमत्वं हेतुः। तर्हि तत् गोत्वं, तदभावः गोत्वाभावः, तदभाववान् गोत्वं कुत्र नास्ति? अश्वे, अश्वे महिष्यादौ इति सम्यक्, केषाञ्चित् तत्र कन्फ्यूजन् अस्ति, केषाञ्चित् विवेको नास्ति इति। गौः कः, महिषः कः इत्यत्र
बहूनां विवेको नास्ति, किन्तु अश्वः अन्यः इति स्पष्टं प्रतीयते। अस्तु वा? तर्हि अतः अश्वः स्वीक्रियते इति न, पुस्तके अश्वः अस्ति इति कृत्वा। अन्यथा घटः स्वीकर्तुं शक्यते। मनुष्यः कदाचित् मनुष्यः गौर्भवति। एवं तत्र प्राचीनकाले गुरवः कथं तर्जयन्ति स्म इति ज्ञायते वा? तत्र नाटकादिषु एतादृशं डैलाग् वर्तते, अयम् अत्यन्तं गौर्वर्तते इति। इत्युक्ते अत्यन्तं जडः, भोजनमात्रं कार्यम्, किमपि न अवगच्छति इत्यभिप्रायेण अयं पशुर्वर्तते, अयं गौर्वर्तते इति वदन्ति स्म। अतः मनुष्योऽपि कदाचित् गौर्भवति। अतः मनुष्यः मास्तु, अश्वः इति भवतु। सम्यक्। तत् गोत्वं तदभावः, गोत्वाभावः तदभाववान् अश्वः। तत्र किं वर्तते? अश्वत्वं वर्तते। किं न वर्तते? सास्नादिमत्वं न वर्तते। भो, तत्र खलु समन्वयः कर्तव्यः। अवगतं वा? गोत्वादारभ्य गोत्वे समन्वयः न कर्तुं शक्यते। गोत्वादारभ्य सास्नादिमत्वे समन्वयः कर्तव्यः। सम्यक्। तत् गोत्वं तदभावः गोत्वाभावः तदभाववान् अश्वः, तद्वृत्ति अश्वत्वं, तदवृत्ति सास्नादिमत्वं, तदवृत्तित्वं सास्नादिमत्वे, तदभाववदवृत्तित्वं सास्नादिमत्वे, व्याप्यत्वं सास्नादिमत्वे। सम्यक् जातः समन्वयः। इदानीं व्यापकत्वं गोत्वे अस्ति इति वक्तव्यम्। एतावत्पर्यन्तं व्याप्यत्वं सास्नादिमत्वे अस्ति इति उक्तम्। इतः परं व्यापकत्वं गोत्वे अस्ति इति वक्तव्यम्। इत्युक्ते तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वं गोत्वे अस्ति इति वक्तव्यम्। तत्पदेन किं स्वीक्रियताम्? सास्नादिमत्वं। तदधिकरणं गौः, गोः इति न, गौः। भेदः अवगम्यते खलु? किमस्ति? स्पष्टमस्ति इति वा? गोः इति षष्ठी, गौः इति अपेक्षितं। तत् सास्नादिमत्वं, तदधिकरणं गौः। अस्तु, प्रसङ्गादेकं प्रश्नं पृच्छामि वा? सास्नादिमत्वम् इत्यत्र आदिपदेन किम्? आदौ सास्ना नाम किमिति वा? सास्ना तु ज्ञायते। सास्नादि आदि किम्? आदिपदेन किम्? किं किं? मन्दं मन्दं वदतु। लाङ्गूलादिकं तत् अत्यन्तम् अतिव्याप्तं भवति खलु। शृङ्गः, लाङ्गूलं, ककुत्, ककुत्, ककुदः ग्रहणम्। आदिपदेन ककुदः, ककुत् इति ज्ञायते वा? केवलं भारतीयगौः या वर्तते तत्रैव अस्ति। अतः भारतीया या सा एव गौः। यतो गोर्लक्षणं तत्रैव अस्ति। सास्नादिमत्वं कुत्र अस्ति? जर्सी मध्ये अस्ति वा? तर्हि सा का? सा का? सा गौर्न, किमपि अन्यः जातिविशेषः। सा न महिषी, न अश्वः, न गौः, अन्यत् किमपि न मनुष्यः इति केन उक्तम्? तर्हि गोघृतम् इत्युक्ते यद् घृतम् उपलभ्यते तद् गोघृतं न। अस्तु, प्रकृतमनुसरामः। आदिपदेन ककुत् स्वीक्रियते इति। लाङ्गूलादिकं स्वीकृत्य प्रयोजनं नास्ति, तद् अतिव्याप्तं भविष्यति लक्षणं। सास्नादिमत्वं गोर्लक्षणम् इति वक्तव्यं खलु। आदिपदेन लाङ्गूलं स्वीकृतं चेत् अतिव्याप्तिः। अतः आदिपदेन ककुद्मत्वं स्वीकर्तव्यमस्ति। ककुत् अतिप्रसक्तः धर्मः। अश्वे एकशफवत्वमस्ति, न किन्तु बहुत्र अस्ति, महिष्ये अस्ति। ककुत्, ककुत् इत्येव तस्य शास्त्रीयं समाधानं तदेव। अस्तु अस्तु, इदानीं किम् आरभ्य कुत्र समन्वयः? सास्नादिमत्वम् आरभ्य गोत्वे समन्वयः कर्तव्यः। गोत्वे व्यापकत्वम् अस्ति इति वक्तव्यं। गोत्वे तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वम् अस्ति इति वक्तव्यं। सम्यक्। तत्
सास्नादिमत्वं तदधिकरणं गौः तदधिकरणे कस्य अत्यन्ताभावो वर्तते न हि गोत्वस्य अत्यन्ताभावः गोत्वस्य तत्र सत्त्वात् कस्य अत्यन्ताभावः अश्वत्वस्य अत्यन्ताभावः तर्हि तदधिकरणवृत्त्यत्यन्ताभावः इत्युक्ते अश्वत्व अत्यन्ताभावः सम्यक् तत्प्रतियोगी अश्वत्वं तदप्रतियोगी गोत्वं सम्यक् तर्हि तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी गोत्वम् अप्रतियोगित्वं गोत्वे सम्यक् तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वं गोत्वे व्यापकत्वं गोत्वे सम्यक् एवं रूपेण व्याप्यं व्यापकञ्च अस्माभिः ज्ञातव्यं वर्तते स्पष्टं खलु न अवगतं कस्य उदाहरणत्वेन हाँ नाम तत् सास्नादिमत्वं यस्मिन् अधिकरणे वर्तते गवि तस्मिन् गवि अविद्यमानः कोऽपि धर्मः वक्तुं शक्यते किन्तु शास्त्रमर्यादामनुसृत्य अश्वत्वं घटः पटः इदं सर्वं खलु किमर्थं वृक्षस्य वृक्षः नास्ति तत्र मया अवगम्यते किन्तु नूतनानि पदानि उपयुज्य किमपि प्रयोजनं न सिद्ध्यति खलु तर्हि अश्वत्व प्राणिनां चर्चा चलति चेत् गौः अश्वः पदार्थानां चर्चा चलति घटः पटः पुरुषाणां च चैत्रः मैत्रः देवदत्तः यज्ञदत्तः इति 6-7 नैयायिकानां मनसि सन्ति तत्पर्याप्तं सम्यक् वा इदानीं व्याप्यं नाम किमिति जातं व्यापकं नाम किमिति जातं व्याप्तिः का इति व्याप्तेर्लक्षणं ज्ञायते वा साध्याभाववदवृत्तित्वम् इति उच्यते खलु साध्यं नाम व्यापकं साध्यं नाम व्यापकं खलु तर्हि तत्स्थले साध्यस्थले तत् इति पदं स्थापयतु तर्हि किं भविष्यति अतः इदं तु पठितम् अस्माभिः अधुनैव तदभाववदवृत्तित्वम् इति पठितं खलु तत्पदस्य स्थाने साध्यपदं योजयन्तु तर्हि किं लभ्यते साध्याभाववदवृत्तित्वम् इति लभ्यते तर्हि तदेव वा व्याप्यं व्याप्तिः सर्वं समानं वा समानं वा व्याप्तिः का इति प्रश्नः व्याप्तेर्लक्षणं ज्ञायते वा हा इति वा इति उच्यते हेत्वधिकरणवृत्ति अत्यन्त इदं हेतुस्थले तत् इति पदं स्थापयतु तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वम् इदं तु साध्यस्य लक्षणं भो व्याप्त्योः भेदः ज्ञायते वा इति मम प्रश्नः लक्षणं तु समानं दृश्यते साहचर्यनियमो व्याप्तिः साहचर्यं नाम अविनाभावः सम्बन्धः अविनाभावः इत्युक्ते तदभाववति एतन्न भवेत् तदेव तदभाववदवृत्तित्वम् इदमेव खलु अन्यत् किम् भोः एवमेव साध्याभाववदवृत्तित्वम् इदमेव व्याप्तिः का साध्याभाववदवृत्तित्वम् व्याप्तिः का साध्याभाववदवृत्तित्वम् समन्वयः कर्तुं शक्यते वा समन्वयः कर्तुं शक्यते वा पर्वतो वह्निमान् धूमादित्यत्र साध्यं वह्निः साध्याभावः वह्न्यभावः साध्याभाववान् महाह्रदः तद्वृत्तिः मीनादिः तदवृत्तिः धूमः तदवृत्तित्वम् अतः साध्याभाववदवृत्तित्वम् कोऽपि क्लेशः न अनुभूयते वा वो मया व्याप्तिलक्षणं पृष्टं खलु भवन्तः धूमे किमर्थं समन्वयं कुर्वन्ति सम्यक् श्रद्धया शृण्वन्तु इदं व्याप्तिलक्षणं खलु व्याप्तेर्लक्षणं खलु धूमे समन्वयः किमर्थः
पृथिव्याः लक्षणं किं? गन्धवत्वं पृथिव्याः लक्षणं। समन्वयः जले क्रियते वा? यस्य लक्षणम् उच्यते तत्र खलु समन्वयः कर्तव्यः। इदानीं व्याप्तिलक्षणम् उक्त्वा धूमे समन्वयः क्रियते, इदम् उचितं वा? व्याप्तेर्लक्षणं खलु तत्। साध्याभाववदवृत्तित्वम् इति कस्य लक्षणं? व्याप्तेः खलु समन्वयः धूमे क्रियमाणः अस्ति। सम्यक् मम प्रश्नः अवगतः? व्याप्तेर्लक्षणं वदामि इति प्रतिज्ञां कृत्वा धूमे समन्वयं करोति इति सम्यक् वा? धूमः व्याप्तिर्वा? धूमः एव व्याप्तिर्वा? धूमे व्याप्तिर्वर्तते इति सम्यक्। धूमे व्याप्तिर्वर्तते सम्यक् वा? धूमे व्याप्तिर्वर्ततां, किन्तु व्याप्तिलक्षणस्य समन्वयः व्याप्तौ वा धूमे वा? पृथिवीलक्षणस्य समन्वयः पृथिव्यां वा जले वा? तर्हि व्याप्तिलक्षणस्य समन्वयः व्याप्तौ कर्तव्यो वा व्याप्ये कर्तव्यो वा? व्याप्तौ खलु कर्तव्यः। वयं कुत्र कुर्वन्तः स्मः? धूमे। तर्हि दोषः खलु अयं? दोषो वा न वा? तर्हि किं क्रियताम्? सम्यक् एकम् अंशम् अवगच्छन्तु। नैयायिकानामपि बहुधा भ्रान्तिर्भवति। साध्याभाववदवृत्तित्वं व्याप्तेः लक्षणं न। साध्याभाववदवृत्तित्वं व्याप्तेः लक्षणं न। किं तर्हि? साध्याभाववदवृत्तित्वं व्याप्तिः, न तु व्याप्तेर्लक्षणं। साध्याभाववदवृत्तित्वं व्याप्तिः। सम्यक्? व्याप्तिः व्याप्यस्य लक्षणम्। व्याप्तिः यत्र वर्तते सः व्याप्यः। व्याप्तिः यत्र वर्तते सः व्याप्यः। व्याप्तिमान् व्याप्यः। सम्यक् अवगम्यते वा? व्याप्तिः कुत्र वर्तते? व्याप्ये धूमे वर्तते। वह्निव्याप्तिः कुत्र वर्तते? धूमे वर्तते। क्लेशः कः इत्युक्ते ग्रन्थानामपि तथैव नाम अस्ति। व्याप्तिलक्षणं, सिद्धान्तलक्षणं, सिंहलक्षणं। लक्षणं लक्षणमिति व्यवहारं कृत्वा अस्माकं कः भ्रमः अस्ति? व्याप्तिलक्षणं व्याप्तिलक्षणम् इति वदामः, किन्तु वस्तुतः तद् व्याप्तेः लक्षणं न, व्याप्तिरेव। व्याप्तिः व्याप्यस्य लक्षणं। तर्हि किं जातं? व्याप्तिः ఈజ్ ఈక్వల్ టు व्याप्यत्वं। व्याप्ये व्याप्यत्वं वर्तते इत्युक्ते अन्यत् किमपि वर्तते इति न, व्याप्ये व्याप्तिः वर्तते इत्याशयः। व्याप्ये व्याप्तिः वर्तते। यत्र व्याप्तिः वर्तते तत् व्याप्यम् इति व्यवह्रियते। सम्यक्? व्याप्तिः व्याप्यस्य लक्षणं। व्याप्तिः व्याप्यस्य लक्षणं। व्याप्तिः का? साध्याभाववदवृत्तित्वं। कस्य लक्षणमिदं? व्याप्यस्य लक्षणम्। अतः धूमे समन्वयः क्रियते। सम्यक् वा? अवगतं? व्याप्तेर्लक्षणं न, साध्याभाववदवृत्तित्वं व्याप्तिस्वरूपं, न तु व्याप्तेर्लक्षणं। व्याप्तौ विद्यमानः असाधारणो धर्मः न, व्याप्ये विद्यमानः असाधारणो धर्मः। सम्यक् वा? अयं प्रश्नः व्युत्पत्तिपरीक्षार्थं तत्र तत्र कर्तुं शक्यते। यतोहि लक्षणं कण्ठे भवति। व्याप्तिलक्षणम् उच्यताम् इत्युक्ते साध्याभाववदवृत्तित्वमिति वदिष्यति। समन्वयं करोतु इत्युक्ते धूमे समन्वयो भविष्यति। धूमे किमर्थं समन्वयः कृतः? व्याप्तिलक्षणं खलु इत्युक्ते उपरि दृष्टं खं सूचयति। अनन्तरं खसूची इति पदं श्रुतं वा? निन्दार्थम् उच्यते। वैयाकरणखसूची इति खं सूचयति इति। तद्वद् न कुर्वन्तु। यद्यपि व्याप्तिलक्षणं व्याप्तिलक्षणं व्याप्तिलक्षणमिति व्यवहारः अस्ति, किन्तु व्याप्तेः स्वरूपमेव तत्, न तु तद्गतः असाधारणो धर्मः। सम्यक्? अतः
साध्याभाववदवृत्तित्वं धूमस्यैव। यतोहि व्याप्तिः धूमे वर्तते, व्याप्तिः धूमे वर्तते, व्याप्यत्वं धूमे वर्तते। व्याप्तिः का? साध्याभाववदवृत्तित्वं कुत्र वर्तते? धूमे। तर्हि धूमे समन्वयः कर्तव्यः। व्याप्तिः धूमस्य, व्याप्तिः व्याप्यस्य लक्षणं। सम्यक् वा? अवगतम्? अवगम्यते वा? तर्हि साध्याभाववदवृत्तित्वं व्याप्तिः कस्य लक्षणं? व्याप्यस्य लक्षणम्। अतः व्याप्ये समन्वयः क्रियते, व्याप्तौ समन्वयः न कर्तव्यः। अवगम्यते? स्पष्टमस्ति? स्पष्टं खलु? इदानीं लास्ट् एकम्, इदं वाच्यं ज्ञेयत्वात् इत्यत्र व्याप्तिः कुत्र वर्तते इति उच्यताम्। पश्यन्तु, पर्वतो वह्निमान् धूमात् इत्यत्र वह्निव्याप्तिः धूमे वर्तते। सम्यक्? साध्यव्याप्तिः हेतौ भवति यदि हेतुः समीचीनः तर्हि। इदानीम् इदं वाक्यमहं पुनः पुनः न वदामि। यदि हेतुः समीचीनः इति अयम् अंशः इतः परं फिट् क्रियताम्। सद्धेतुस्थले एव मया सर्वं निरूप्यते, हेत्वाभासः पश्चात् द्रष्टव्यः। अनुमानप्रयोगे साध्यव्याप्तिः हेतौ भवति। सम्यक्? तर्हि वह्निव्याप्तिर्धूमे वर्तते। इयं गौः सास्नादिमत्वादित्यत्र गोत्वव्याप्तिः सास्नादिमत्वे वर्तते। सम्यक्? तद्वत् इदं वाच्यं ज्ञेयत्वात् इत्यत्र व्याप्यं किं, व्यापकं किं, व्याप्तिः कुत्र वर्तते इति वक्तुं शक्यते वा? साध्यं व्यापकं, हेतुः व्याप्यः, हेतौ साध्यव्याप्तिः वर्तते। सर्वदापि हेतौ साध्यव्याप्तिर्वर्तते। हेतुः कः? ज्ञेयत्वं। तत्र साध्यव्याप्तिर्वर्तते इत्युक्ते वाच्यत्वव्याप्तिर्वर्तते। सम्यक्? वाच्यत्वं तु व्यापकं। सम्यक्? ज्ञेयत्वं व्याप्यं। तर्हि ज्ञेयत्वे व्याप्तिरस्ति इति वक्तव्यं, ज्ञेयत्वे व्याप्यत्वमस्ति इति वक्तव्यम्। इत्युक्ते किमस्ति? साध्याभाववदवृत्तित्वं वर्तते इति वक्तव्यं। सम्यक्? वक्तुं शक्यते इतः परं? गोत्वाभाववदवृत्तित्वं सास्नादिमत्वे अस्ति इति यथा उक्तं, वह्न्यभाववदवृत्तित्वं वह्न्यभाववदवृत्तित्वं धूमे अस्ति इति यथा उक्तं, तद्वत् वाच्यत्वाभाववदवृत्तित्वं ज्ञेयत्वे अस्ति इति वक्तव्यं। शक्यते खलु? तत्पदेन साध्यं। किं साध्यं? तत् वाच्यत्वं, तदभावः वाच्यत्वाभावः, तदभाववान् वाच्यत्वं कुत्र नास्ति? वाच्यत्वं कुत्र नास्ति इति पश्यतु। तत्पदेन वह्निः, वह्न्यभावः, वह्न्यभाववान् कः? महाह्रदः। तत्पदेन गोत्वं, तदभावः गोत्वाभावः, तदभाववान् अश्वः। तद्वत् तत् वाच्यत्वं, तदभावः वाच्यत्वाभावः, तदभाववान् कः? कोऽपि न भवति वा? ब्रह्म वा? सर्वोऽपि पदार्थः वाच्यः एव वा? वाच्यत्वं सर्वत्र अस्ति वा? सर्वं शब्देन बोधयितुं शक्यते वा? सम्यक् विचिन्त्य वदन्तु। बुद्धेश्चालनार्थं यत्नं कुर्वन्तु। वाच्यत्वं सर्वत्र अस्ति वा? वाच्यत्वम् इत्युक्ते शक्त्या वृत्त्या बोध्यत्वं सर्वत्र अस्ति वा? ब्रह्म ब्रह्म इति न वदन्तु, तर्कशास्त्रे चिन्तनं चलति खलु। तर्हि यतो वाचो निवर्तन्ते तत्सर्वम् अत्र नापेक्षितम्। सर्वं वाच्यं वा? तादृशः कोऽपि पदार्थः भवद्भिः ज्ञायते वा यत्र वाच्यत्वं नास्ति? अनुभवे वाच्यत्वं नास्ति वा? वाच्यत्वं न भवति वा तत्र? तद्बोधयितुं शब्दो नास्ति वा? नास्ति वा?
भामती पठिता अस्ति वा? भामती सर्व नाम चतुस्सूत्री पठिता वा? तर्हि ह्यः कुत्रचित् कक्षायां भामती उदाहरणं केनचित् उक्तमासीत्। सः अयं भामती भवता अधीता अस्ति खलु? किञ्चिद् वा? कियत्पर्यन्तं पठितं? किम् अधिकरणमिति उच्यताम्? अध्यासभाष्यमेव वा? मया विवक्षितं वाक्यं प्रायः शास्त्रयोनित्वाधिकरणे वर्तते। एकं वाक्यमस्ति भोः शास्त्रयोनित्वाधिकरणे। इक्षुक्षीरगुडादीनां माधुर्यरसभेदः सरस्वत्या अपि आख्यातुं न शक्यते इति अस्ति। इक्षुदण्डः ज्ञायते खलु? क्षीरं शर्करा गुडं तत्सर्वं ज्ञायते एव, तेषां माधुर्यं वर्तते। किन्तु इक्षुदण्डस्य माधुर्यम् अन्यादृशं, क्षीरस्य माधुर्यम् अन्यादृशं, सम्यक् खलु? गुडस्य माधुर्यम् अन्यादृशं। माधुर्याणां परस्परं भेदः वर्तते खलु? वर्तते खलु? कथं ज्ञातः? तद् रसनेन्द्रियेण माधुर्याणां भेदः ज्ञातुं शक्यते। अस्तु, केन शब्देन वक्तुं शक्यते? अनुभूयते, ज्ञातुं तु शक्यते, वक्तुं शक्यते वा? तद्वाचकं पदमस्ति वा? शक्त्या वृत्त्या शब्दबोध्यत्वम् अपेक्षितं खलु? तत्र भामतीकारेरुच्यते सरस्वत्यापि वक्तुं न शक्यते इति। अस्माभिः न, सरस्वत्यापि आख्यातुं न शक्यते इति वाक्यमस्ति भामत्याम्। अवगतं वा? इक्षुक्षीरगुडादीनां माधुर्यरसभेदः सरस्वत्याप्याख्यातुं न शक्यते। तर्हि स्थलं लब्धं खलु यत्र वाच्यत्वं नास्ति। चायमस्ति वा? तर्हि इदानीं चिन्तयन्तु, अहं यदुक्तवान् तत् सम्यक् वा न वा इति। इक्षुक्षीरगुडादीनाम् अहं यथा वदामि तथैव आनुपूर्वी स्यात् इति मम ग्यारेण्टी नास्ति, किन्तु एतादृशं वाक्यं शास्त्रयोनित्वाधिकरणे अस्ति। कदाचित् एवं स्यात्, अहं न शक्यते इति वदामि खलु, तन्न इति आदौ स्यात् प्राचीनशैली, न हि शक्यते इति कदाचित् स्यात्। इक्षुक्षीरगुडादीनां माधुर्यरसभेदो वा मधुररसभेदो वा इति किमपि स्यात्। इक्षुक्षीरगुडादीनां माधुर्यरसभेदः सरस्वत्याप्याख्यातुं न शक्यते। वाच्यत्वं केवलान्वयि। इदं पदं वक्तव्यमासीत् खलु? वाच्यत्वं केवलान्वयि इत्युक्ते केवलान्वयित्वं वाच्यत्वे वर्तते इत्युक्ते किं वर्तते? किं नाम केवलान्वयित्वं? तत् केवलान्वयि लिङ्गम्। हेतोर्विषये चर्चा नास्ति भोः। कश्चित् पदार्थः केवलान्वयी इत्युक्ते यस्य अत्यन्ताभावः वक्तुं न शक्यते सः केवलान्वयी। यस्य अत्यन्ताभावः वक्तुं न शक्यते, यः अत्यन्ताभावस्य प्रतियोगी न भवति सः केवलान्वयी। इत्युक्ते अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयित्वम्। अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयित्वं। सरलया भाषया यस्य अत्यन्ताभावो न भवति सः केवलान्वयी। वाच्यत्वं केवलान्वयी इति व्यवहारः। कोऽर्थः? वाच्यत्वस्य अत्यन्ताभावो नास्ति। अस्य कोऽर्थः? वाच्यत्वं सर्वत्र अस्ति। अत्यन्तं सरलया भाषया वक्तव्यं चेत् वाच्यत्वं सर्वत्र अस्ति। वाच्यत्वस्य अत्यन्ताभावः कुत्रापि नास्ति। वाच्यत्वम् अत्यन्ताभावस्य प्रतियोगी न भवति। वाच्यत्वम् अत्यन्ताभावस्य अप्रतियोगी। वाच्यत्वम् अत्यन्ताभाव अप्रतियोगी। वाच्यत्वे अत्यन्ताभाव अप्रतियोगित्वं वर्तते। वाच्यत्वे केवलान्वयित्वं वर्तते। सम्यक्? सर्वत्र विद्यमानत्वम् इति वक्तव्यं चेत् कः क्लेशः इत्युक्ते तत्र क्षुद्रशङ्काः कर्तुं शक्यन्ते।
संयोगेन विद्यमानत्वं वा आधेयतावच्छेदकसम्बन्धः कः केन सम्बन्धेन आधेयत्वं केन रूपेण आधेयत्वम् इत्युक्ते तद् शरीरं विस्तृतं भविष्यति। आधेयतावच्छेदकधर्मः वक्तव्यः, आधेयतावच्छेदकसम्बन्धः वक्तव्यः इति कृत्वा किमुच्यते अत्यन्ताभाव अप्रतियोगित्वं। सम्यक् यस्य अत्यन्ताभावो न भवति। सम्यक् वा? तर्हि वाच्यत्वं तादृशं सर्वत्र अस्ति। वाच्यत्वं सर्वत्र अस्ति, किन्तु मया स्थलं प्रदर्शितं खलु। सरस्वत्याप्याख्यातुं न शक्यते। तर्हि तत्र माधुर्यरसभेदः ज्ञातुं शक्यते। वाच्यत्वमस्ति वा? केन पदेन तदुच्यते? प्रश्नः अवगतो वा? वाच्यत्वं केवलान्वयी इति सिद्धान्तः। वाच्यत्वस्य अत्यन्ताभावः कुत्रापि नास्ति। वाच्यत्वं सर्वत्र वर्तते। किन्तु अहम् एकं स्थलं प्रदर्शितवान् यत्र ज्ञेयत्वं तु अस्ति, वाच्यत्वं नास्ति। माधुर्यरसभेदः सरस्वत्याप्याख्यातुं न शक्यते, किमुत मनुजैः। सरस्वत्या एव न वक्तुं शक्यते, अस्माभिर्वक्तुं शक्यते वा इति एकः प्रश्नः। अहं वदामि, तार्किकाः वदन्ति इति। सम्यक्। अहं किमर्थं? तार्किकाः वदन्ति एकं पदमस्ति, एकं पदमस्ति, येन पदेन सः माधुर्यरसभेदः अपि शक्त्यावृत्त्या बोधयितुं शक्यते। अस्ति भो एकं पदं, समीचीनं लाजिक् अस्ति, स्मरन्तु। युक्तिः समीचीना। सर्वम् इति पदस्य कोऽर्थः? सर्वमिति पदस्य कोऽर्थः? सर्वं खलु अर्थः। तर्हि माधुर्यरसभेदः सर्वपदस्य अर्थो न वा? सर्वं खलु सर्वपदस्य अर्थः। तर्हि सर्वपदार्थे माधुर्यरसभेदः अन्तर्भवति न वा? तर्हि जातं सर्वपदेन उच्यते। केन पदेन? नाम तस्मिन् माधुर्यरसभेदे वाच्यत्वम् अस्ति इति मया वक्तव्यं। किं पदं तस्य वाचकं? सर्वपदं वाचकं। सर्वपदस्य कोऽर्थः? सर्वमर्थः। सर्वं खलु अर्थः। तर्हि माधुर्यरसभेदः अर्थो न वा? अर्थ एव। सर्वपदस्य अर्थे सोऽपि अन्तर्भवति। तर्हि वाच्यत्वम् आगतम्। इदं मया न उच्यते। गत्वा दीपिकां पश्यन्तु, दीपिकायाम् अस्ति इदम् उत्तरम्। दीपिकायामेव वर्तमानम् उत्तरम् अहम् सर्वपदाभिधेयत्वं सर्वत्र वर्तते इति। सर्वपदाभिधेयत्वं सर्वत्र वर्तते, तर्हि माधुर्यरसभेदेपि वर्तते, अतः वाच्यत्वं सर्वत्र वर्तते। अस्तु वा? इदं सर्वं प्रसङ्गात् चिन्तितम्। इदानीं प्रकृतमनुसरामः। तत्र इदं वाच्यं नेयत्वादित्यत्र किं कर्तव्यं? नेयत्वे व्याप्तिरस्ति इति वक्तव्यं। नेयत्वे व्याप्यत्वम् अस्ति इति वक्तव्यं। व्याप्यत्वम् ఈజ్ ఈక్వల్ టు వ్యాప్తిः, तन्न विस्मरन्तु। व्याप्यत्वं व्याप्तिः अनयोः समानः अर्थः। व्याप्यत्वं व्याप्तिः अनयोः एकः एव अर्थः। कः अर्थः? साध्याभाववदवृत्तित्वं, व्यापकाभाववदवृत्तित्वं, तदभाववदवृत्तित्वम् इत्यर्थः। सम्यक्। तत्पदेन साध्यं व्यापकं स्वीकर्तव्यं। व्यापकं किं? वाच्यत्वं। सम्यक्। तदभावः वाच्यत्वाभावः। तदभाववान् नास्ति। तर्हि कथम् अग्रे गन्तव्यं? क्लेशः जातः खलु। केवलान्वयि साध्यं वा हेतुर्वा यदि भवति तर्हि साध्याभाववदवृत्तित्वं तत्र योजयितुमेव न शक्यते। केवलान्वयिनः पदार्थस्य अभावः न प्रसिद्धः इति कृत्वा। सम्यक् वा? अवगतम्? किन्तु तत्र व्याप्यत्वं तु अस्ति इति वक्तव्यं। व्याप्यत्वस्य लक्षणं नाम व्याप्यत्वं तु नास्ति, नाम साध्याभाववदवृत्तित्वं नास्ति, व्याप्यत्वं तु अस्ति इति वक्तव्यं। तर्हि किं कर्तव्यं? किं कर्तव्यम् इत्युक्ते इदं लक्षणं परित्यक्तव्यम्, अन्यत् किमपि वक्तव्यम्। अत एव केवलान्वयि पदार्थेषु इदं लक्षणं न अन्वेति इति कृत्वैव
अस्य एकं नाम दत्तमस्ति तार्किकैः पूर्वपक्षव्याप्तिः इति। अवगतं वा? इयं व्याप्तिः साध्याभाववदवृत्तित्वम् इति व्याप्तिः वर्तते खलु, सा पूर्वपक्षव्याप्तिः। पूर्वपक्षव्याप्तिः इत्यस्य अयमर्थः न पूर्वपक्षिणा उक्तम् इति न अर्थः। सर्वत्र समन्वयो न भवति, बहुषु स्थलेषु समन्वयो भवति, किन्तु केवलान्वयी साध्यं वा हेतुर्वा यदि वर्तते तर्हि अभावघटिता खलु इयम्, अतः समन्वयो न भवति। अवगतं वा? साध्यं वा हेतुर्वा यदि केवलान्वयी वर्तते तर्हि तत्र पूर्वपक्षव्याप्तिः न समन्वेति। कुतः? पूर्वपक्षव्याप्तिः अभावघटिता इति कृत्वा केवलान्वयी पदार्थस्य अभावः एव वक्तुं न शक्यते। सम्यक्? तर्हि तत्र किमपेक्षितं? तदर्थम् अन्या सिद्धान्तव्याप्तिरपेक्षिता। सम्यक् अस्ति? सिद्धान्तव्याप्तेः उभयत्र समन्वयो भवति। केवलान्वयी साध्यं वा भवतु, तद्भिन्नं साध्यं वा भवतु, उभयत्र समन्वयो भवति इति कृत्वा सा सिद्धान्तव्याप्तिः। इयं तु पूर्वपक्षव्याप्तिः। पूर्वपक्षिणा उक्तमिति न, उभयमपि तार्किकैरेव उक्तं। सम्यक्? तर्हि व्याप्तिः द्विविधा, पूर्वपक्षव्याप्तिः सिद्धान्तव्याप्तिश्चेति। पूर्वपक्षव्याप्तिः साध्याभाववदवृत्तित्वं, सिद्धान्तव्याप्तिः दीपिकायाम् उक्ता हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्यसामानाधिकरण्यम्। न श्रुतं? न श्रुतं वा? अत्यन्तं सरलम्। आदौ साध्यसामानाधिकरण्यमिति केवलं चिन्तयन्तु। सिद्धान्तव्याप्तिः का? साध्यसामानाधिकरण्यम्। साध्यं कीदृशं? हेत्वधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगी। भोः जागरूकतया शृण्वन्तु, अत्यन्तम् ईज़ी। व्यापकं यत् तदेव इदं। तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी साध्यं भवेत्। व्यापकं साध्यं तु व्यापकं खलु। तर्हि तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी यत् साध्यं तावत्पर्यन्तम् अंशः भवद्भिः ज्ञायते। तत्पदेन हेतुः स्वीकर्तव्यः इत्येव खलु। हेतु समानाधिकरण इति वा उच्यताम्, हेत्वधिकरणवृत्ति इति वा उच्यताम्, अर्थः समानः। समानाधिकरणः इत्युक्ते तदधिकरणवृत्तिः, सामानाधिकरण्यम् इत्युक्ते तदधिकरणवृत्तित्वम्। केवलं पदमेव भिद्यते, अर्थः स एव। हेतु समानाधिकरण अत्यन्ताभावः इत्युक्ते हेत्वधिकरणवृत्ति अत्यन्ताभावः। सम्यक्? तादृश अत्यन्ताभावस्य अप्रतियोगी यत् साध्यं तावत्पर्यन्तम् अंशः भवतां सिद्धः एव वर्तते। इत्युक्ते व्यापकं साध्यं भवेत् इति आशयः। इदं व्यापकस्य लक्षणमिति उक्तं खलु। तदधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वं व्यापकस्य खलु लक्षणं। तर्हि किं जातं? तत् धूमः हेतुः, तदधिकरणं महानसः। तदधिकरणवृत्त्यत्यन्ताभावः इत्युक्ते वह्नेरत्यन्ताभावः वक्तुं न शक्यते वह्नेस्तत्र सत्त्वात्, किन्तु घटात्यन्ताभावः तत्प्रतियोगी घटः, तदप्रतियोगी वह्निः, तदेव साध्यं। हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी साध्यं। तावदागतं वा? आगतं वा? हेतु समानाधिकरण अत्यन्ताभाव अप्रतियोगी साध्य, तावदागतं वा? इतः परं साध्य सामानाधिकरण्यं हेतौ अस्ति इति वक्तव्यं। व्याप्तिः, सिद्धान्तव्याप्तिः हेतौ अस्ति इति वक्तव्यं। व्याप्तिः कुत्र अस्ति? व्याप्तिः व्याप्ये भवति। तर्हि प्रकृते अपि व्याप्तेः समन्वयः कुत्र? व्याप्तिलक्षणस्य न, व्याप्तेः समन्वयः। व्याप्तिलक्षणं न इदं, व्याप्तिस्वरूपम्। इयं सिद्धान्तव्याप्तिः, सा पूर्वपक्षव्याप्तिः। इदं स्मरन्तु, इदं बेसिक् वर्तते। कदाचित् नैयायिकानामपि तत्र स्खलनम् अस्ति, अतः अहं पुनः पुनः कण्ठघोषं कृत्वा वदन्नस्मि। अस्तु वा? सिद्धान्तव्याप्तिः का? हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी साध्यसामानाधिकरण्यम्। साध्यपर्यन्तम् अस्माभिः ज्ञायते एव। व्यापकस्य लक्षणं चिन्तितं खलु, तर्हि तदागतं साध्यं तादृशं भवेत्। इतः परं साध्यसामानाधिकरण्यं हेतौ अस्ति इति केवलं निरूपणीयमस्ति। साध्यसामानाधिकरण्यं हेतौ अस्ति इति निरूपणीयम्। साध्यसामानाधिकरण्यम् इत्युक्ते साध्याधिकरणवृत्तित्वम्। सामानाधिकरण्यं नाम
तदधिकरणवृत्तित्वं तर्हि साध्यसामानाधिकरण्यमित्युक्ते साध्याधिकरणवृत्तित्वं साध्यं वह्निः साध्याधिकरणं महानसः साध्याधिकरणवृत्तिः धूमः साध्याधिकरणवृत्तित्वं धूमे सम्यक् तर्हि हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्यसामानाधिकरण्यं धूमे सिद्धान्तव्याप्तिः धूमे सम्यक् पुनः मिलित्वा एकं कुर्मः हेतुः धूमः हेत्वधिकरणं महानसः हेत्वधिकरणवृत्तिः या अत्यन्ताभावः इत्युक्ते घटात्यन्ताभावः हेत्वधिकरणवृत्त्यत्यन्ताभावप्रतियोगी घटः हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगी वह्निः तदेव साध्यं हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्यं वह्निः हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्याधिकरणं महानसः हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्याधिकरणवृत्ति धूमः वृत्तिः धूमः हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्यसामानाधिकरण्यं धूमे तर्हि सिद्धान्तव्याप्तिः धूमे सम्यक् वा इदं किमपि क्लिष्टं नास्ति सम्यक् लिखित्वा स्थाप्यते चेत् पिरामिड् रूपेण चित्रम् एकं बुद्धौ स्थाप्यते चेत् कोऽपि क्लेशो नास्ति सम्यक् अवगतं वा व्याप्यत्वं द्विविधं व्याप्यत्वम् अथवा व्याप्तिः द्विविधा पूर्वपक्षव्याप्तिः सिद्धान्तव्याप्तिश्चेति पूर्वपक्षव्याप्तिः का साध्याभाववदवृत्तित्वं सिद्धान्तव्याप्तिः का हेत्वधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगि साध्यसामानाधिकरण्यम् उभयविधा अपि व्याप्तिः कुत्र वर्तते व्याप्ये वर्तते व्याप्तिः व्याप्यस्य असाधारणो धर्मः व्याप्तिः व्याप्यस्य लक्षणम् यद्यपि व्याप्तिलक्षणमिति व्यवहारः अस्ति किन्तु इदं व्याप्तिलक्षणं न इदं व्याप्तेः स्वरूपम् इयमेव व्याप्तिः इयं व्याप्तिः व्याप्यस्य लक्षणम् अतः व्याप्ये धूमे समन्वयः क्रियते सम्यक् तर्हि अद्य अस्माभिः किं किं पठितं व्याप्यं नाम किं व्यापकं नाम किं पूर्वपक्षव्याप्तिः का सिद्धान्तव्याप्तिः का इदं जातं न्यूनदेशवृत्तित्वरूपं व्याप्यत्वं कीदृशम् अधिकदेशवृत्तित्वरूपं व्यापकत्वं कीदृशं तस्य कुत्र अपेक्षा अस्ति अयं व्याप्यो धर्मः व्यापको धर्मः इति यत्र उच्यते जातिस्थले तत्र तादृशी परिभाषा उपयुज्यते अनुमितिप्रयोगावसरे तु एतादृशं व्याप्यत्वं व्यापकत्वं वा धूमवह्निस्थले यद्यपि समन्वेति तथापि बहुत्र यत्र हेतुसाध्ययोः समनय्यत्यं वर्तते तत्र न्यूनदेशवृत्तित्वं वा अधिकदेशवृत्तित्वं वा न भवति तर्हि तादृशस्थले अन्यल्लक्षणं वक्तव्यमेव आपतति तर्हि तदेव सर्वत्र भवतु अवगतं वा इदं सर्वं पठितमेव स्यात् खलु केवलं रिविजन् तदेव सर्वं पठितमेव भवति किन्तु भवन्तः न प्रदर्शयन्ति अद्य स्वामिपादैः यथा उक्तं नातिमानिता ज्ञायते इति न प्रदर्शनीयम् इति खलु भवताम् आशयः अत्यन्तं विनीताः ज्ञायते इदं सर्वं किन्तु नैव प्रदर्श्यते वयं जानीमः इति वदतु पश्यामः एकघण्टां यावत् किं वदति इति सम्यक् न वदति इति तदनन्तरं पश्यामः सम्यक् खलु मया यद् उक्तं तत् सम्यक् न वा इदं भवद्भिः पूर्वं ज्ञायते स्म संस्कारः दृढः जातः मम उक्त्वा सर्वेषां दृढो जातः वा नैयायिकानां मते तथा नास्ति इति जानन्ति वा नैयायिकानां मतं किमिति जानन्ति वा अनुभवजन्यः संस्कारः स्मृतेः हेतुः स्मृतिं जनयित्वा संस्कारो नश्यति तर्हि श्वः परीक्षा अस्ति स्मृत्वा आगच्छतु नैव स्मरामि चेत् संस्कारो नश्यति परीक्षायां नैव स्मर्यते सम्यक् खलु तर्हि नैयायिकाः पुनः पुनः कथं स्मर्तुं शक्नुवन्ति
तेषां मते यदि स्मरणेन संस्कारो नश्यति तर्हि पुनः स्मरणं कथम्? स्मृतं चेत् संस्कारो नष्टः खलु। इदानीं तद्विषयकः संस्कारो नास्ति तर्हि पुनः स्मर्तुमेव न शक्येत। तर्हि किम्? स्मरन्ति खलु ते अपि। तर्हि तत्र नैयायिकैः किमुच्यते इत्युक्ते अनुभवजन्यः संस्कारः, संस्कारः स्मृतेः हेतुः, स्मृतिः संस्कारं नाशयति, इदं सम्यक्। किन्तु सा स्मृतिः एकं नूतनं संस्कारम् उत्पादयति। सा स्मृतिः अपि संस्कारम् उत्पादयति, अन्यथा कथं पुनस्मरणं स्यात्? पुनस्मरणं तु भवति खलु। देवदत्तः एकवारं दृष्टः, सः अनन्तरं स्मृतः, इतः परं देवदत्तः स्मर्तुमेव न शक्यते वा? शक्यते। कुतः? पूर्वतनः संस्कारः नष्टः चेदपि स्मरणेन इतोप्येकः संस्कारः उत्पादितो वर्तते। सम्यक् अवगम्यते वा? समापयामः अधुना। मम विचारः इत्युक्ते हेत्वाभासः आरभ्यते चेत् सर्वांशेन समाप्तिः तु अद्य तु न भवति। तर्हि हेत्वाभासाः श्वः। पश्यन्तु, किमर्थम् अहम् अद्य व्याप्तिं, व्यापकं, व्याप्यम् इदं सर्वम् उक्तवान् इत्युक्ते श्वः यदा हेत्वाभासविशेषाः द्रष्टव्याः, हेत्वाभाससामान्यलक्षणं तु सरलं, किन्तु हेत्वाभासविशेषाः यदा द्रष्टव्याः भवन्ति तत्र पूर्वपक्षव्याप्तेः प्रतिबन्धं करोति, सिद्धान्तव्याप्तिप्रतिबन्धो भवति, कदाचित् साक्षादनुमितिप्रतिबन्धो भवति, कदाचित् परामर्शस्य प्रतिबन्धो भवति इति विचाराः सन्ति। सम्यक् वा? तर्हि तत्र पूर्वपक्षव्याप्तिः उपस्थिता भवेत् खलु। अतः तत् प्राक् वक्तव्यमेव। सोपाधिको हेतुर्व्याप्यत्वा सिद्धः इति श्रुतं खलु। सोपाधिको हेतुर्व्याप्यत्वा सिद्धः। अग्रे किम्? उपाधिः कः? साध्यव्यापकत्वे सति साधनाव्यापकत्वम् इति अस्ति खलु। तर्हि व्यापकत्वं नाम किम्, अव्यापकत्वं नाम किम्, व्याप्यत्वं नाम किम्, इदं सर्वं ज्ञातव्यमेव, अन्यथा कथं समन्वयो भविष्यति। अतः आदौ तद्विषयकं संस्कारं पालिश् कृत्वा, विषयं तु जानन्ति एव, किन्तु श्वः यदा अहं विषयं प्रविशामि तदानीं नैव स्मर्यते चेत् तत्काले तदेव वक्तव्यम् आपतति। अतः अद्य मया किं कृतं? सामग्री सम्पादिता। श्वः वेगेन, इत्युक्ते 9 हेत्वाभासाः सन्ति, नवानामपि विषये विस्तरेण वक्तुं न शक्यते चेदपि उपाधि नाम सोपाधिकः विस्तरेण वक्तव्यः। तत्र बहूनां कन्फ्यूजन् भवति। हेत्वाभाससामान्यलक्षणं, सोपाधिको हेतुः, अनन्तरं संक्षेपेण ये हेत्वाभासाः वक्तुं शक्यन्ते तेषां विषये श्वः चिन्तनं कुर्मः। उच्चैः उच्चैः। यत्र साम्यमस्ति तत्र किं वैलक्षण्यम् इत्यपि वक्तव्यम्। अस्तु, समापयामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। Mm-hmm.